व्याख्या मुद्रां करसरसिजैः पुस्तकं शङ्खचक्रे बिभ्रद्भिन्नस्फटिकरुचिरे पुण्डरीके निषण्णः अम्लानश्रीरमृतवृषदैरंशुभिः प्लावयन्माम् आविर्भूयाद्दनगमहिमा मानसे वागधेशः। कृष्णाय वासुदेवाय हरये परमात्मने प्रणतः क्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृत शौर्यम् इति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः। समेषां स्वागतं वर्तते तस्मिन् महाभाष्य व्याख्याने। विभाषादिक् समासे बहुव्रीहौ इति सूत्रस्य व्याख्यानं पूर्वदिने संजातं। यत्र भवता भाष्यकारेण प्रतिपादितं यत् अत्र सूत्रे कस्य सर्वनाम संज्ञां विदधाति इदं सूत्रं तत्रोक्तं दिग्नामान्यन्तराले इति सूत्रेण विहितः यः बहुव्रीहि समासः तत्रैव वैकल्पिकं विधिं विदधाति इदं सूत्रम्। यतो हि बहुव्रीहि विषये सर्वनाम संज्ञायाः सर्वथा निषेधो भवति न बहुव्रीहो इति सूत्रेण, किन्तु इदं सूत्रं तत्र विभाषादिक् समासे बहुव्रीहौ दिक् समास बहुव्रीहि विषये वैकल्पिकं विधानं सर्वनाम संज्ञायाः विदधाति। अत्र दिग्ग्रहणस्यापि प्रयोजनम् अत्र चिन्तितम्, अनन्तरं समासग्रहणस्य, अनन्तरं बहुव्रीहिग्रहणस्य। बहुव्रीहिग्रहणविषये तत्र भूयान् विचारः सञ्जातः यत् अत्र न बहुव्रीहो इति सूत्रं वर्तते, यत् येन प्राप्तिन्यायेन इदं सूत्रं न बहुव्रीहो इति यस्य सूत्रस्य बाधकं भवति न च द्वन्द्वे च इति सूत्रस्य। कथं पुरस्ताद्बाधाः अनन्तरान् विधीन् बाधन्ते नोत्तरान् इति अयं नियमः तत्र जागर्ति, तेन न बहुव्रीहो इत्यस्य प्रतिषेधं बाधिष्यते, द्वन्द्वे च इत्येवं प्रतिषेधं न बाधिष्यते इत्युक्तम्। अनन्तरं भाष्यकारेण समाहितम् अथवा इत्यनेन, अथवा अत्र ये कस्मान् न भवति या पूर्वा सूत्रा अस्य उन्मुग्धस्य सोऽयं पूर्वोत्तर उन्मुग्धः तस्मै पूर्वोत्तराय देहि इति विषये कथं न भवति। अत्र तत्रोक्तं लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य ग्रहणम् अत्र लाक्षणिकं वर्तते न प्रतिपदोक्तम्, अतः अत्र न भवति इत्येव समाहितम्। अनेनैव रीत्या अत्र बहुव्रीहिग्रहणे विषयेपि समाधानं भवति। भाष्यकारः एतत् सूत्रस्थं बहुव्रीहिपदं तत्र प्रत्याख्याति। स कथयति यद्येवं नार्थो बहुव्रीहिग्रहणेन द्वन्द्वे कस्मान्न भवति लक्षणप्रतिपदोक्तयोः प्रतिपदोक्तस्य विग्रहणम् उत्तरार्थं तत्र तर्हि बहुव्रीहिग्रहणं कर्तव्यं, न कर्तव्यं क्रियते तत्रैव न बहुव्रीहो इति। द्वितीयं कर्तव्यं बहुव्रीहिरेव बहुव्रीहि तत्र यथा स्यात् बहुव्रीहिभावेन यो बहुव्रीहि तत्र मा भूत् एकैकस्मै देहि इत्यत्र। अत्र एकैकस्मै इत्यत्र किं भवति, अत्र एकं सूत्रं वर्तते, तत्र सूत्रमस्ति एकं बहुव्रीहिवत्। अत्र आबाधे च इति सूत्रेण द्वित्वं भवति, अनन्तरम् एकं बहुव्रीहित् इत्यनेन द्विरुक्तः एकः शब्दः बहुव्रीहि स्यात् इत्यनेन बहुव्रीहिवद्भावः भवति। तेन बहुव्रीहिवद्भावात् अत्र यतो हि अत्र बहुव्रीहिवद्भावः न तु बहुव्रीहित्वम् इति कृत्वा अत्र न बहुव्रीहि इति सूत्रेण निषेधः न भवति, तेन एकैकस्मै प्रयोगः सिद्ध्यति। अतः
अत्र बहुव्रीहि भावेन यत्र बहुव्रीहि वर्तते तत्र निषेधः न स्यात् इति कृत्वा अत्र बहुव्रीहि ग्रहणस्य आवश्यकता नास्ति। भाष्यकारः कथयति अत्र बहुव्रीहि ग्रहणस्य तत्रापि प्रयोजनं नास्ति, समासे इति वर्तते, यतो हि यत्र बहुव्रीहि उद्भावः तत्र समासः कश्चन नास्ति इति कृत्वा अत्र प्रयोगस्य स्वरूपं नास्ति, अर्थात् तत्र आवश्यकता न वर्तते। एवं रूपेण समाहितं समासो यो बहुव्रीहि, अर्थात् यत्र बहुव्रीहिवत् भावः भवति तस्य ग्रहणं न भवति, अपि तु यत्र समासः एव वर्तते बहुव्रीहि तत्रैव इदं सूत्रं प्रवर्तते इति प्रतिपादितम्। अनेन बहुव्रीहि ग्रहणस्य प्रत्याख्यानं भवति। अन्ये ये सन्ति व्याख्याकाराः ते एतस्मिन् विषये कथयन्ति यत् अत्र स्पष्टार्थं बहुव्रीहि ग्रहणं वर्तते। प्रायः समेपि इत्थमेव स्वीकुर्वन्ति यत्र अत्र बहुव्रीहि पदस्य प्रत्याख्यानं भवति, स्पष्टप्रतिपत्तये अत्र बहुव्रीहि ग्रहणं कृतं वर्तते बहुव्रीहि इति पदम्। एतस्मिन् विषये ये भाष्य व्याख्यातारः नागेशभट्टप्रभृतयः काय्यटप्रभृतयः सन्ति तेपि तथैव अङ्गीकुर्वन्ति। तेन किम् अत्र बहुव्रीहि ग्रहणस्य प्रत्याख्यानं भवति न वा यत्र विचारः उपस्थितः भवति। यद्यपि विचारदृष्ट्या तु प्रत्याख्यानं भवति, यद्यपि भाष्यकारः बहुव्रीहि ग्रहण विषये बहुविचारं कृतवान्, बहुव्रीह्यो बहुव्रीहि द्वितीयं कर्तव्यं क्रियते, अत्र न बहुव्रीह्यो इत्यत्र बहुव्रीहि ग्रहणस्य उत्तरार्थं स्वीकृत्य तत्र तथा व्याख्यानं कृतवान्, तेन एकैकस्मै इत्यत्र दोषः न इत्यपि कथितवान्, किन्तु समासे इति वर्तते इति कृत्वा तेन बहुव्रीहिं विशेषयिष्यामः समासो वा यो बहुव्रीहि इति रूपेण तत्रापि बहुव्रीहि ग्रहणस्य उत्तरार्थत्वम् अपि खण्डितवान्। अनेन तत्र बहुव्रीहि इति पदस्य प्रत्याख्यानं जायत एव। अत्र विलक्षणमिदं वर्तते, तत्र स्वयं भाष्यकारः एतस्य प्रत्याख्यानं विददाति, वार्तिककारः एतस्मिन् विषये मौनं वर्तते। तर्हि किं करणीयम्? यदा भाष्यकारस्य या पूर्वा प्रतिज्ञा या बहुवारं श्राविता अनेन जनेन, तया दृष्ट्या तु अत्रापि व्यदतो व्याघात दोषो भवति। तो वदतो व्याघात दोषस्य वारणं कथम् अत्र स्यात्? अत्रापि इत्थमेव विचारणीयं, यद्यपि समासः वर्तते, तो समास इत्यनेन बहुव्रीहि इत्यस्य स्वरूपं तत्र आयाति, तेन अत्र दोषः वार्यते, किन्तु अत्र यदा बहुव्रीहिवत् भावः भवति तो बहुव्रीहिवत् भावः यथा तत्र यत् सूत्रं वर्तते बहुव्रीहि एकं बहुव्रीहिवत् इत्यनेन, तनेन किं जायते? यदा अत्र बहुव्रीहि केवलं बहुव्रीहि संज्ञा भवति, तो बहुव्रीहि संज्ञा तो समासस्यैव जायते, तो बहुव्रीहिवत् भावः भवति तो बहुव्रीहि समासवत् भावः भवति इति स्वीकर्तुं शक्यते। अन्यथा केवलं बहुव्रीहिवत् भावस्य कथनस्य आवश्यकता एव न स्यात्। यदा बहुव्रीहि भावः स्यात् तदा बहुव्रीहिवत् भावेन यो बहुव्रीहि तस्य मा भूत्, यत्र स्वातन्त्र्येण बहुव्रीहि समासः तत्रैव प्रवर्तेत इति रीत्या अत्र बहुव्रीहि ग्रहणं तु चरितार्थं भवत्येव। अतः एतदपि नास्ति प्रयोजनं समासे इति वर्तते, तेन बहुव्रीहिं विशेषयिष्यामः समासो यो बहुव्रीहि इति यद् भाष्यस्य व्याख्यानं वर्तते, तत् मन्ये केवलं कथञ्चित् बहुव्रीहि ग्रहणस्य प्रयोजन प्रत्याख्यानाय वर्तते, किन्तु वास्तविकतया तस्य प्रत्याख्यानं न भवति इति वक्तुं शक्यते। अतएव अन्ये व्याख्यातारः ये सन्ति ते स्पष्टार्थम् अत्र बहुव्रीहिं कृतवन्तः सन्ति। अनेन ज्ञायते अत्र उत्तरार्थम् अर्थात् न बहुव्रीहि सूत्रे तस्य उत्तरार्थं विभाषादिक्समासे बहुव्रीह्यो इति सूत्रे बहुव्रीहि ग्रहणस्य चरितार्थता वर्तते एव इति भाष्यकारेण एव स्वयं सूच्यते।
एतदपि नास्ति प्रयोजनं यत् कथनं वर्तते यस्य समाधानं तत्र न कृतं यद्यपि एकदेशी भाष्येन तस्य किञ्चित् यथा समाधानं क्रियते तथापि तत् खण्डितं भवति कृत्वा तदेव एकदेशीत्वं तस्य जायते। तो इत्थम् एतस्य समाधानं कर्तुं शक्यते। अनेन भाष्यकारस्य तात्पर्यम् आगच्छति। अथ च सूत्रकाररीत्यापि बहुव्रीहिग्रहणस्य प्रयोजनं सिद्ध्यति। अधुना न बहुव्रीहौ इति सूत्रं वर्तते। न बहुव्रीहौ इति सूत्रं यदस्ति तत् बहुव्रीहिविषये सर्वनामसंज्ञायाः प्रतिषेधं कथयति। अत्रापि मतद्वयं वर्तते। प्रथमं मतं यत् सर्वैः तत्र स्वीकृतं वर्तते पूर्वतया तदेव यत्र बहुव्रीहौ इति सप्तमी वर्तते। कस्मिन् अर्थे सप्तमी अस्ति? अत्र सति सप्तमी नास्ति अपितु विषय सप्तमी वर्तते। तो बहुव्रीहि विषये इत्यर्थः। बहुव्रीहित्वं नाम बहुव्रीहि कर्तुम् इच्छा यदा भवति सा तत्र शब्दसाधनकर्तुः तदैव इदं सूत्रं प्रवर्तते। अतएव अत्र सूत्रस्य वृत्तिः वर्तते बहुव्रीहौ चिकीर्षिते सर्वनाम संज्ञा न स्यात्। त्वकं पिता यस्य स त्वत्क पितृकः अहकं पिता अस्य इति मत्क पितृकः एवं रूपेण अत्र विचारः जायते। तत्र अहं पिता यस्य त्वं पिता अस्य इति यदा विग्रहः भवति तदा सर्वनाम संज्ञा युष्मत् शब्दस्य अस्मत् शब्दस्य प्राप्नोति। तस्मिन् समये न बहुव्रीहौ इति सूत्रम् उपस्थितं भवति। एतत् सूत्रं सर्वनाम संज्ञायाः निषेधं विदधाति। तेन तस्मिन् समये सर्वनाम संज्ञा न प्रवर्तते। सर्वनामत्वाभावात् अत्र अव्ययसर्वनाम अकच् प्राक्टेः इति सूत्रेण अत्र अकच् प्रत्ययः न भवति। अकच् प्रत्ययाभावात् अत्र केवलं कौ प्रत्ययः स्वार्थिकः भवति। तेन प्रत्योत्तरपदयोश्च इति सूत्रेण पर्यन्तभागस्य युष्मत् इत्यत्र त्व इति आदेशः अस्मित्यत्र म इति आदेशे कृते सति त्वत्कपितृकः मत्कपितृकः एवं रूपेण तत्र साधित्वं भवति। अतएव अत्र त्वत्कपितृकः मत्को पितृकः एवं रूपेण उदाहरणं सिद्धान्तकौमुद्यादौ तत्र दत्तं वर्तते। अतएव तत्र लिखितं वर्तते इह समासात् प्रागेव प्रक्रियावाक्ये सर्वनाम संज्ञा निषिध्यते। अत्र विचारः यः जातः सिद्धान्तकौमुद्यां तत्र यदि चेत् इदं सूत्रं न स्यात् अर्थात् विग्रहवाक्ये एव सर्वनाम संज्ञा न स्यात्। समास संज्ञायां जातायां यदा बहुव्रीहि समास संज्ञा भवति अनन्तरं चेत् सर्वनाम संज्ञा निषेधः भवति तर्हि लौकिक विग्रहवाक्य समये तत्र अकच् प्रत्यये सति त्वकत् पितृकः मकत् पितृकः इत्येव रूपं स्यात्। त्वत्क पितृकः मत्क पितृकः इति रूपं न स्यात्। अतेऽत्र कच् उच्यते। अन्यथा लौकिक विग्रहवाक्ये एव वाक्ये इव तत्रापि अकच् प्रवर्तेत स च समास तत्रापि नाम अलौकिक विग्रहवाक्ये प्रवर्तेत स च समासोऽपि श्रूयेत यथा अतिक्रांतो भवन्तम् इति अतिभवकान् इति वत्। एवं रूपेण तत्र विचारः सञ्जातः। तादृशः एव विचारः अत्र भाष्यकारेण अपि उच्यते। न बहुव्रीहौ किम् उदाहरणं? प्रिय विश्वाय। अत्र प्रियः विश्वः यस्य। अत्र विश्व शब्दः तत्र जगद्वाची नास्ति अपितु सर्वपर्यायो वर्तते। जगद्वाची चेत् स्यात् तर्हि संज्ञा विषयः स्यात्। असंज्ञायाम् इत्यनेन स्वयमेव तत्र निषेधः स्यात्। न बहुव्रीहि इति सूत्रस्य तत्र प्रवृत्तेः आवश्यकता एव नास्ति। अन्यथा प्रियं विश्वं यस्य एवं रूपेण विग्रहः क्रियते चेत् तर्हि विश्व शब्दः
तत्र जगद्वाची स्यात्, किन्तु प्रियः विश्वः यस्य, विश्वः अर्थात् सर्वोऽपि यः पदार्थः, सर्वोऽपि जनः यस्य प्रियः वर्तते, मुक्तः कश्चन व्यक्तिविशेषः। तो एवं प्रिय विश्वः यदा भवति तस्मिन् समये किं स्यात्, तत्र बहुव्रीहि समासः स्यात्। बहुव्रीहि समास संज्ञायां जातायां यदा सर्वनाम संज्ञा भवति, यतो हि सर्वनाम संज्ञा अत्र जायते अनेनैव सूत्रेण, तत्र तदन्तस्यापि भवति सर्वनाम संज्ञा, अर्थात् सर्वादिगणपठितस्य सर्वादिगणपठितान्तस्यापि सर्वनाम संज्ञा भवति। एवं कश्चन अपि विचारः तत्र जायते। तो तद्रीत्या अत्रापि तथा स्यात्। तो तस्य वारणं कथं भवेत् इति तत्र विचारः। अत्र भाष्यकारः एतस्मिन् विषये किञ्चित् विचारयति, कथयति विश्वप्रियाय प्रियविश्वाय इति प्रयोगः न भवितुमर्हति। कथं? नैतदस्ति प्रयोगः, सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन भवितव्यम्। वक्षच्चेतत् बहुव्रीहौ सर्वनाम संख्ययो रूपसंख्यानम् इत्यत्र विश्वप्रियाय इति भवितव्यम्। अर्थात् सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन वक्तव्यम्, अर्थात् न बहुव्रीहौ इति सूत्रम्। तस्यैव बहुव्रीहि संज्ञकस्य सर्वनाम संज्ञायाः प्रतिषेधं विदधाति यः शब्दः सर्वान्तः बहुव्रीहि संज्ञकः भवेत्। अत्र च सर्वान्तः बहुव्रीहि संज्ञकः शब्दः न भवितुमर्हति। कथं? तत्र वार्तिकं वर्तते बहुव्रीहौ सर्वनाम संख्ययो रूपसंख्यानम्। बहुव्रीहि समासे विषये तत्र सर्वनाम संज्ञकस्य संख्यावाचकस्य शब्दस्य पूर्वप्रयोगः भवति। सप्तमी विशेषणे बहुव्रीहौ इति सूत्रं, तत्र पूर्वप्रयोगं विदधाति बहुव्रीहि समासे विषये। तत्र सर्वनाम संज्ञकः यः शब्दः, संख्यावाचकः यः शब्दः, सोऽपि विशेषणरूपेणैव वर्तते। तेन विशेषणत्वात् तस्य पूर्वं प्रयोगः स्यात्। फलतः अत्र विश्वप्रियः इति रूपं स्यात्, न तु प्रियविश्वः इति। तो सर्वाद्यन्तस्य बहुव्रीहेः अत्र अभावात् एतस्य सूत्रस्य प्रवृत्तिरेव न स्यात् इति प्रतिपादितवान् भाष्यकारः। सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन भवितव्यम् वक्षच्चैतत् बहुव्रीहौ सर्वनाम संख्यो रूपसंख्यानम् वार्तिकं वर्तते। तत्र विश्वप्रियाय इति सूत्रस्वरूपं स्यात्। तो विश्वप्रिय इति शब्दस्य संजाते तत्र सर्वाद्यन्त स्वरूपस्य अभावात् सर्वाद्यन्त बहुव्रीहिरेव अयं शब्दः न स्यात्। फलतः अत्र एतस्य निषेध सूत्रस्य प्रवृत्तिर्न भवेत्। तदा प्रश्नः भवति इदं तर्हि द्व्यन्याय त्र्यन्याय अत्र कथं स्यात्? तत्र संख्यायाः संख्ये परतन्त्रत्वात् विशेषणत्वम् अत्र जायते। अतः अत्र तु भवितुमर्हति। यदि हि अन्य शब्दः बहुव्रीहि तत्र सर्वादिगणे पठितः वर्तते, तो अत्र द्व्यन्याय त्र्यन्याय इत्यत्र यतो हि द्विशब्दः त्रिशब्दः संख्यावाची विशेषणत्वेन युज्यते एव इति कृत्वा अत्र बहुव्रीहि समासस्य सर्वाद्यन्तस्य सत्वात् अत्र तु निषेधा इदं सूत्रं चरितार्थं भवति। ननु चात्रापि सर्वनाम्नैव पूर्व निपातेन भवितव्यम्। प्रश्नः भवति अत्रापि सर्वनाम्नः पूर्व निपातं स्यात्। तदा उच्यते नैष दोषः वक्षत्येतत् संख्या सर्वनाम्नयोः यो बहुव्रीहि परत्वात् तत् संख्यायाः पूर्वनिपातो भवति। अत्र विचारः संजातः वक्षत्येतत् अर्थात् सप्तमी विशेषणे बहुव्रीहि इति सूत्रविषये। तत्र एवं भूतः विचारः आगतः, यदा संख्या सर्वनाम्नौ उभयोऽपि समावेशः तर्हि कस्य पूर्वनिपातः स्यात्? एतस्याम् अवस्थायां तत्र वार्तिककारः कथयति संख्या सर्वनाम्नोर् यो बहुव्रीहि परत्वात् तत् संख्यायाः पूर्वनिपातः। परत्वात् इति कथनस्य किं तात्पर्यं? यतो हि संख्या तत्र सर्वनाम संख्यो रूपसंख्यानम् इत्यत्र सर्वनाम शब्दानन्तरं तत्र संख्या शब्दस्य उल्लेखः। अतः परत्वात् संख्यायाः तत्र
बलवत्ता भविष्यति, अतः संख्या पूर्वनिपातो भवति। तेन द्व्यन्याय त्र्यन्याय इत्यत्र अत्र प्रयोग किं नाम तत्र समासः भवति, तस्य निषेधः अत्र न बहुव्रीहि इति सूत्रं करिष्यति। अग्रे तत्र पुनः विचार्यते इदं चाप्युदाहरणं प्रियविश्वायै ननु चोक्तं विश्वप्रियाय इति वक्तव्यं तदा उच्यते वक्ष्यते तत् वा प्रियस्य, अर्थात प्रिय शब्दस्य वैकल्पिकः पूर्वनिपातः भवति। एकदा भवति एकदा न भवति। यदा पूर्वनिपातः भवति तदा विश्व प्रिय विश्वाय इति भविष्यति, तो तत्र निषेधः इदं सूत्रं चरितार्थं भवति। पुनः अत्र विचारः ननु न खल्वपि अवश्यं सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन भवितव्यं किं तर्हि असर्वज्ञान्तस्यापि भवितव्यं किं प्रयोजनं अकच्मापो। अत्र पुनः विचारयति भवतु नाम प्रिय शब्दस्य पूर्वनिपातः न स्यात् विश्व शब्दस्य पूर्वनिपातः स्यात्, तर्हि तत्र सर्वनाम संज्ञायाः प्रयोजनं न स्यात्। अत्र भाष्यकारः तत्र स्वयमेव तत्र पृथक्तया तस्य व्याख्यानं ददाति। ननु खल्वपि अवश्यं सर्वाद्यन्तस्य बहुव्रीहेः प्रतिषेधेन भवितव्यम्। एवं नास्ति, यदा सर्वाद्यन्तः यः बहुव्रीहिः तस्यैव तत्रैव निषेधः प्रवर्तेत, यत्र असर्वाद्यन्तः बहुव्रीहिः तत्रापि एतस्य निषेधस्य प्रवृत्तिः भवति। तत्र प्रश्नः भवति अत्र प्रयोजनं किं स्यात्। यदि सर्वाद्यन्तः बहुव्रीहिः स्यात् तर्हि तस्य सर्वनाम संज्ञायां जातायां प्रिय विश्वाय इति न भवितव्यं भविष्यति, प्रिय विश्वस्मै इति न भवेत्। एतदर्थं तत्र सर्वनाम संज्ञा निषेधस्य फलं वर्तते, किन्तु विश्वप्रिया इत्यत्र किं फलं स्यात्। तत्रोच्यते अकच् मा भूति। तत्र सर्वनाम्नाम् अकच् प्राक्टेः अत्र विश्वशब्दस्य अत्र अकच् प्रत्ययः न भवति इति तस्य निषेधः सिद्ध्यति। प्रश्नः भवति किञ्च स्यात् यद्यत्र अकच् स्यात्, अर्थात् अत्र अकच् प्रत्ययः स्यात् तर्हि किं स्वरूपं स्यात्। तो विश्वक इति स्यात्, विश्वकप्रियाय इति भवेत्। तर्हि अकच् यदि अत्र अकच् स्यात् को न स्यात्, अर्थात् क प्रत्ययः न भवेत्। पुनः तथैव पूर्व कथितः एव प्रश्नः आगच्छति कश्चेदानीं काकचोर् विशेषः, अर्थात क प्रत्यये अकच् प्रत्यये वा तत्र स्वरूपे कश्चन भेदः आगच्छति वा अथवा नैव आगच्छति। विशेषः नाम काकचोर विशेषणां तत्र शब्द स्वरूप भेद विषये कश्चन विशेषः अस्ति न वा, तत्रोच्यते अत्र तु विशेषः नास्ति, किन्तु यादृशः एवं भूतः शब्दः यः हलन्तः शब्दः वर्तते, यथा त्वत् मत् तत् तत्र युष्मत् शब्दः स्मत् शब्दः इति विषये। तदेव भाष्यकारः कथयति व्यञ्जनान्तेषु विशेषः अहकं पिता अस्य मकत् पितृकः त्वकं पिता अस्य त्वकत् पितृकः एवं रूपेण स्वरूपं भवति चेत् अत्र सर्वनाम संज्ञायाः निषेधः न भवति। सर्वनाम संज्ञायाः निषेधे सति त्वत्क पितृकः मत्क पितृकः त्वत्क पितृकः इति रूपं स्यात्। भाष्यकारः स्वयं प्रतिपादयति व्यञ्जनान्तेषु विशेषः अहकं पिता अस्य मकत् पितृकः त्वकं पिता अस्य त्वकत् पितृकः इति प्राप्नोति मत्क पितृकः त्वत्क पितृकः इति चेष्यते। अत्र पुनः तत्र विचारः भवति कथं पुनः इच्छतापि भवता बहिरंगेण प्रतिषेधेन अंतरंगो विधि शक्यो बाधितुम्। अत्र इत्थमस्ति यत् क प्रत्ययः बहिरंगः अकच् प्रत्ययः अंतरंगः। कथं? यतोहि अकच् प्रत्ययः अत्यंत स्वार्थिकः स्वयमेव तत्र टेः प्राक् प्रवर्तते। क प्रत्ययः च बहिरंगः सः तत्र प्रकृतेः परः भवति। तो अत्र बहिरंगेण क प्रत्ययेण
अंतरंगस्य अकच विधेः तत्र वारणं बाधनं कथं स्यात् इति तत्र विचारः भवति। यतोहि असिद्धं बहिरंगम अंतरंगे इति न्यायेन तत्र अंतरंगस्य अकच कार्यस्यैव स्वरूपमत्र भवेत्। बहिरंगस्य क प्रत्ययस्य असिद्धत्वात् तत्र क प्रत्यय स्यादेव नहीं इति भवान् कथं वक्ति। भाष्यकारः तत्र भिन्न रीतितः समाददाति। कथयति एवं नास्ति यत्र सर्वत्र अंतरंगः विधिः बहिरंगम विधिं बाधेत। एवमपि वर्तते अंतरंगानपि विधिं बहिरंगो विधिर्बाधते। यथा गोमत् प्रियः गोमान् प्रियः अस्य इति गोमत् प्रियः अत्र भवति, तो अत्रापि तत्र कार्यं जायते। तो एवं अत्र समाधानं किं वर्तते, किं स्वरूपमस्ति। अत्र प्रत्ययोत्तर पदयोश्च इति सामान्येन एतत् सूत्रं ज्ञापकं भवति यत् बहिरंगोऽपि समासाश्रयः बहिरंगोऽपि तत्र बहिरंगोऽपि समासाश्रयः विधिम् अंतरंगं बाधते। अर्थात समासाश्रयः वयः बहिरंगः सः अंतरंगं विधिं बाधते। अत्र तु समासाश्रयः एव विधि वर्तते क प्रत्ययः, सः तत्र अंतरंगम तत्र अकच प्रत्ययं बाधते। यतोहि अकच प्रत्ययः समासस्य स्वरूपं नास्ति। एवं रूपेण कश्चन समाधानः किंचित् समाधानम् अत्र विहितं। क्रियते तत्र यत्नः प्रत्ययोत्तर पदयोश्च इति। अत्र लुग् विषये तद् ज्ञापकं वर्तते। अत्र उच्यते ननु चेहापि क्रियते न बहुब्रीहि, अर्थात बहुब्रीहि इति सूत्रेण न बहुब्रीहि इति सूत्रेण अत्रापि तत्र निषेधः स्यात्। तत्र उच्यते अस्ति अन्यत् एतस्य वचने प्रयोजनम्, अर्थात न बहुब्रीहि इति सूत्रस्य प्रयोजन किंचित् वर्तते वा न वा वर्तते। तदा उच्यते किं प्रिय विश्वाय। तो प्रिय विश्वाय इति प्रयोजनं तत्र दत्तमेव वर्तते। तत्र उच्यते अत्र तु प्रिय विश्वाय इत्यत्र न बहुब्रीहि इति सूत्रस्य आवश्यकता एव नास्ति। कथम्? उपसर्जन प्रतिषेधेनापि एतस्सिद्धम्। संज्ञोपसर्जनी भूतास्तु न सर्वादयः इति वार्तिकं तत्र सर्वादीन सर्वनामानि इति सूत्रे उक्तं वर्तते। तेन अत्र उपसर्जनत्वात् स्वयमेव एतस्य सर्वनाम संज्ञा न स्यात्, न बहुब्रीहि इति सूत्रस्य आवश्यकता एव नास्ति इति तत्र भाष्यकारः प्रतिपादयति। पुनः अपि भाष्यकारः तत्र उच्यते, कथयति अयं खल्वपि बहुब्रीहि